श्रीवारि चानल् प्रेक्षक महाशैलो स्वागतं श्री सरस्वती अष्टोत्तरशतनामावली ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजाय नमः ॐ पुस्तकभृते नमः ॐ ज्ञानमुद्राय नमः यै नमः ॐ परायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापातकनाशिन्यै नमः ॐ महाश्रयायै नमः ॐ मालिण्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्सवायै नमः ॐ दिव्याङ्गायै सुरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ पीतायै नमः विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखा विभूषितायै नमः ॐ सात्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ भामाय विन्दाय नमः ॐ गोमत्यै नमः ॐ शिवायै नमः ॐ जटिलायै नमः ॐ विन्ध्यवासाय नमः ॐ विन्ध्याचलविराजिताय नमः चिण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म नमः ॐ ब्रह्मज्ञानैकसाधनायै नमः सौधामिन्यै नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्राय नमः ॐ सुरपूजिताय नमः ॐ सुवासिन्यै नमः ॐ सुनासायै नमः ॐ विनिद्रायै नमः ॐ पद्मलोचनाय नमः ॐ विद्यारूपायै नमः ॐ विशालाक्ष नमः ॐ ब्रह्मजायायै नमः ॐ महाफलायै नमः ॐ त्रैमूर्त्यै नमः ॐकालग्नाय नमः ॐ त्रिगुणाय नमः ॐ शास्त्ररूपिण्यै नमः ॐ शुम्भासुरप्रमथिन्यै नमः ॐ शुभदायै नमः ॐ सर्वात्मिकायै नमः ॐ रक्तबीजनिहन्त्रै नमः ॐ मुण्डायै नमः ॐ अम्बिकायै नमः ॐ मुण्डकाय प्रहरणायै नमः ॐ धूम्रलोचनमर्दनायै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः सुरासुरनमस्कृतायै नमः ॐ कालरात्रै नमः ॐ कलाधरायै नमः रूपसौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराहै नमः ॐ वारिजासनाय नमः ॐ चित्राम्बराय नमः ॐ चित्रगन्धाय नमः ॐ चित्रमाल्यविभूषितायै नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ वन्द्यायै नमः ॐ विद्याधरसुपूजिताय नमः ॐ श्वेताननायै नमः ॐ नीलभुजायै नमः चतुर्वर्गफलप्रदायै नमः ॐ रक्तमध्याय नमः ॐ निरञ्जनायै नमः ॐ हंसासनायै नमः ॐ नीलजङ्गायै नमः బ్రహ్మ విష్ణు శివాత్మికాయ నమ ఇది శ్రీ సరస్వతి అష్టోత్తర శతనామావళి ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి అలాగే